कर्तव्यपरायणा बालिका। शीतकालस्य प्रभातवेलायाम् 8 वर्षीया एका बालिका पुष्पाणि विक्रेतुं मार्गे गच्छति स्म। यदा जनाः स्वस्वगृहेषु शय्याम् अवलम्बन्ते स्म तदा सा बालिका अस्मिन् शैत्ये गृहात् गृहं गच्छति स्म। तां बालिकां दृष्ट्वा स्वगृहात् बहिः आगत्य एकः दयालुः श्रेष्ठी आश्चर्येण ताम् अपृच्छत्, शीतकालस्य प्रातःकाले त्वं गृहात् गृहं भ्रमसि? कथमिदं शैत्यं सहते त्वम्? इदं श्रुत्वा सा शनैः शनैः स्वां शोकपूरितां कथाम् अकथयत्। प्रभो, वयं दरिद्राः। मम पिता अपि पुष्पविक्रेता आसीत्, किन्तु अधुना मम पितरौ रोगाक्रान्तौ शय्याम् अवलम्बितौ स्तः। मम अनुजः 3 वर्षीयः एव अस्ति। ह्यः रात्रौ वयं किमपि न खादाम। प्रभाते खादितुं गृहे किञ्चिदपि नासीत्। क्षुधार्तः मम अनुजः वारं वारं दुग्धं पातुं कथयति स्म। किं करोमि? अहं प्रतिदिनं पुष्पाणि विक्रीय भोजनस्य प्रबन्धं करोमि। अद्य तु शैत्यमधिकं वर्तते। किं करोमि भगवन्? पुष्पाणि गृह्णातु भगवन्। सुन्दरैः एतैः पुष्पैः तव भवनस्य सौन्दर्यं द्विगुणितं भविष्यति इति। दयालुः श्रेष्ठी अचिन्तयत्, अहो, दारिद्र्यं किं न कारयति? इयं बालिका कथमीदृशं शैत्यं सहते? मातरि पितरि भ्रातरि च अस्याः भक्तिः प्रशंसनीया अस्ति। एवं विचिन्त्य सः तां सर्वाणि पुष्पाणि दातुम् अकथयत्। पुष्पाणां मूल्यं सा 20 रूप्यकाणि अकथयत्। पुष्पाणि गृहीत्वा सः तस्यै 50 रूप्यकाणि, कानिचित् वस्त्राणि च दातुमग्रे आगच्छत्। अधुना विस्मयेन सा 50 रूप्यकाणि वस्त्राणि श्रेष्ठिनः मुखं च अपश्यत्। श्रेष्ठी पुनः तां बालिकाम् अवदत्, किं चिन्तयसि त्वं? गृहाण सर्वमेतत्। शीघ्रतया गृहं गच्छ। शीतला इयं वेला, अतः गृहं गत्वा उष्णपेयेन आहारेण च स्वपितरौ भ्रातरं च सन्तोषय। रूप्यकाणि वस्त्राणि च गृहीत्वा अनेकैः धन्यवादशब्दैः कृतज्ञतापूर्णनेत्राभ्यां च श्रेष्ठिनं विलोकयन्ती सा तस्मात् स्थानात् स्वगृहमगच्छत्। श्रेष्ठी तत्र तिष्ठन् इदमेव अचिन्तयत्, विचित्रा गतिः देवस्य।